नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। नूतनवर्षात् देशे बहवः नियमाः परिवर्तयितुं गच्छन्ति। चलितस्य आर्थिकवर्षस्य समाप्तम् अद्य भवति। आगामि एप्रिल् मासात् नूतनवर्षस्य आरम्भः भविष्यति। अतः अस्मात् विषयात् देशे बहवः नियमाः परिवर्तयितुं गच्छन्ति। परिचयपत्रम् एवं धनव्यय कार्ड् इत्येतयोः विषये महत् परिवर्तनं भविष्यति। अपि च PF पुस्तिका विषये महत् परिवर्तनं भविष्यति इति अनुमीयते। एप्रिल् द्वितीयतः विद्यालयेषु कक्षा प्रातः भविष्यति। एप्रिल् मासस्य द्वितीयदिनाङ्कतः बालेश्वर जिल्लायाः सर्वेषु विद्यालयेषु प्रातःकालिका कक्षा भविष्यति। प्रातः 8:30 11:30 कक्षा भविष्यति। एषः नियमः जिल्लायाः सर्वेषु विद्यालयेषु प्रचलिष्यति इति जिल्लाशिक्षा अधिकारिणा सूचना दत्ता अस्ति। 5 प्रमुखाः पुरुषाः राष्ट्रपतिना सम्मानिताः। राष्ट्रपति द्रौपदी मुर्मू इत्यनेन भारतरत्न इत्यनेन 5 प्रमुखजनानां सम्मानः कृतः। अस्मिन् समये 5 प्रमुखाः जनाः देशस्य सर्वोच्चनागरिकसम्मानेन पुरस्कृताः सन्ति। पूर्वप्रधानमन्त्री PV नरसिंहराव, चौधरी चरणसिंहः, हरितक्रान्तिनेता SS स्वामीनाथन्, बिहारस्य पूर्वमुख्यमन्त्री कर्पूरी ठाकुर च भारतरत्नधावने पुरस्कृताः सन्ति। पाकिस्तानदेशः भारतस्य बासुमतीं तण्डुलं चोरयति। सम्पूर्णे विश्वे कुख्यातः पाकिस्तानदेशः भारतस्य तण्डुलानां चौर्यं कर्तुं सज्जतां प्रारभत। भारतीयवैज्ञानिकैः विकसितानां बासुमतीप्रकारकानाम् उन्नतप्रकारकानाम् अधुना चरितबीजानाम् उपयोगेन कृषिः क्रियते। भारतीयकृषिसंशोधनसंस्थायाः वैज्ञानिकाः सूचनां गृहीतवन्तः। भवतां ज्ञातं यत् भारतेन विकसितानां बासुमतीबीजानां 6 प्रजातयः अपहृत्य पाकिस्तानेन अवैधरूपेण संवर्धिताः विक्रियन्ते। भारतीयनौसेनया 23 पाकिस्तानी नागरिकाः उद्धारिताः। 12 घण्टा दीर्घकालीनं संघर्ष अनन्तरं भारतीयनौसेनायाः सफलता अभवत्। समुद्रीयचौराः आत्मसमर्पणं कृतवन्तः। अरब सागरे इरानी मत्स्यपालनपथस्य अपहरणस्य अनन्तरं भारतीयनौसेना चालकदलानाम् उद्धाराय निर्गतवती। INS त्रिशूल इत्यस्य सहायेन भारतीयनौसेना जहाजे स्थितानां सामुद्रिकडाकूनां समर्पणं कर्तुं बाध्यं कृतवती। अनया भारतीयनौसेनया 23 पाकिस्तानी नागरिकाः उद्धारिताः। मुख्यमन्त्रिणा सह 8 अभ्यर्थिनः विजयं प्राप्तवन्तः। 24-2000 वर्षस्य निर्वाचनस्य विषये अधुना राजनैतिकवातावरणं सक्रियम् अस्ति। अरुणाचलस्य 6 पदयुक्तस्य विधानसभायाः 2 लोकसभापदानां च कृते 29 एप्रिल् दिनाङ्के निर्वाचनं भविष्यति। अस्य सज्जता पूर्वमेव आरब्धा, तदा भाजपादलः महत् उपहारं प्राप्तम् अस्ति। मतदानात् पूर्वं भारतीयजनतापक्षस्य 8 अभ्यर्थिनः विजयं प्राप्तवन्तः। भारतीय अन्तरिक्षसंस्थां यूरोपीय अन्तरिक्षसंस्थायाः प्रशंसा। यूरोपीय अन्तरिक्षसंस्थायाः महानिर्देशकः जोसेफ् एस्वकरः भारतीय अन्तरिक्ष अनुसन्धानसङ्घटनस्य प्रशंसा अकरोत्। सः अद्यतनसफलप्रक्षेपणस्य कृते ISRO इत्यस्य प्रशंसा अकरोत्। एस्वकरः अवदत् यत् अन्तरिक्षे विशेषतया चन्द्रे भारतस्य उपलब्धाः अद्भुताः सन्ति। गाजा सीरिया देशयोः इस्रायेल् देशस्य वायुप्रहारः। इस्रायेल् देशेन हिज्बुल् आतङ्कवादी सम्बोधने आक्रमणस्य सन्दर्भे सीरिया देशे प्रबलः वायुप्रहारः इति ज्ञातम्। गत 24 घण्टासु सीरिया देशस्य अलेप्पो नगरस्य समीपे इस्रायेल् सेनायाः विमान आक्रमणे 40तः अधिकाः जनाः प्राणान् त्यक्तवन्तः। सहस्रजनाः घातिताः च इति सूचना प्राप्ता। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।